नमः। अष्टमकक्षायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं षष्ठपाठस्य द्वितीयं भागं पठामः। पाठस्य नाम अस्ति प्रेमलस्य प्रेमल्याश्च कथा इति। प्रस्तुतः पाठः प्रख्यात शिक्षाविद् गिजुभाई इत्यस्य प्रेमला प्रेमली की कहानी इत्यस्याः कथायाः अनुवादः अस्ति। पाठस्य प्रथमे भागे अस्माभिः पठितं यत् श्रान्तः प्रेमलः स्नातुम् उष्णं जलं वाञ्छति। तदा तस्य पत्नी प्रेमली स्वस्य वाक्चातुर्येण जलम् उष्णं कारयति। अधुना अग्रे पठामः। प्रेमलः हण्डीं चुल्याम् अस्थापयत्। किञ्चित् कालानन्तरं च पुनः प्रेमलीम् अपृच्छत्, इदानीं किं करवाणि? प्रेमली अवदत्, किमन्यत्? हण्डीम् अवतारय। आदौ शब्दार्थान् पश्यामः। प्रेमलः इत्यत्र प्रेमल इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। प्रेमलः एतत् संज्ञापदम् अस्ति। हण्डीम् इत्यत्र हण्डी इति ईकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् जलपात्रम्। चुल्याम् इत्यत्र चुल्ली इति ईकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। अन्तिकायाम् इत्यर्थः। चूल्हे पर इति हिन्द्यर्थः। अस्थापयत् इत्यत्र स्था इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति। स्थापितवान् इत्यर्थः। किञ्चित् इति अव्ययपदं वर्तते। स्वल्पम् इत्यर्थः। कालानन्तरम् इति अव्ययपदम् अस्ति। समयानन्तरम् इत्यर्थः। च इति अव्ययपदम् और इति हिन्द्यर्थं बोधयति। पुनः इति अव्ययपदम् अस्ति। भूयः इत्यर्थः। प्रेमलीम् इत्यत्र प्रेमली इति ईकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते। प्रेमलीं प्रति इत्यर्थः। अपृच्छत् इत्यत्र प्रच्छ इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति। पृष्टवान् इत्यर्थः। इदानीम् इति अव्ययपदम् अस्ति। अधुना अथवा अस्मिन् समये इत्यर्थः। किम् इत्यत्र किम् इति मकारान्तसर्वनामशब्दः नपुंसकलिङ्गं द्वितीया विभक्तिः एकवचनम् अस्ति। क्या इति हिन्द्यर्थः। करवाणि इत्यत्र कृ इति धातुः लोट् लकारः उत्तमपुरुषः एकवचनम् अस्ति। कुर्याम् इत्यर्थः। करू इति हिन्द्यर्थः। प्रेमली इत्यत्र प्रेमली इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। प्रेमली एतद् संज्ञापदम् अस्ति। अवदत् इत्यत्र वद् इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति। उक्तवती अथवा अकथयत् इत्यर्थः। किमन्यत् इत्यत्र किम् अन्यत् इति पदविभागः। अथ किम् इत्यर्थः। और क्या इति हिन्द्यर्थः। अवतारय इत्यत्र अव उपसर्गः तृ इति धातुः णिच् इति प्रत्ययः लोट् लकारः
मध्यमपुरुषः एकवचनं च वर्तते। अधः आनय इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। अस्थापयत् अर्थात् स्थापितवान्। कः अस्थापयत्? प्रेमलः अस्थापयत्। प्रेमलः काम् अस्थापयत्? प्रेमलः हण्डीम् अस्थापयत्। प्रेमलः हण्डीं कुत्र अस्थापयत्? प्रेमलः हण्डीं चुल्याम् अस्थापयत्। अपृच्छत् अर्थात् पृष्टवान् अथवा पृष्टवती। कः अपृच्छत्? प्रेमलः अपृच्छत्। प्रेमलः काम् अपृच्छत्? प्रेमलः प्रेमलीम् अपृच्छत्। प्रेमलः कदा प्रेमलीम् अपृच्छत्? प्रेमलः किञ्चित् कालानन्तरं प्रेमलीम् अपृच्छत्। प्रेमलः किञ्चित् कालानन्तरं कथं प्रेमलीम् अपृच्छत्? प्रेमलः किञ्चित् कालानन्तरं पुनः प्रेमलीम् अपृच्छत्। प्रेमलः किञ्चित् कालानन्तरं च पुनः प्रेमलीं किम् अपृच्छत्? प्रेमलः किञ्चित् कालानन्तरं च पुनः प्रेमलीम् इदानीं किं करवाणि इति अपृच्छत्। पुनः च प्रेमलः किं कृतवान् इति पश्यामः। हण्डीमवतार्य प्रेमलः पृच्छति। अधुना प्रेमली वदति, अधुना हण्डीं स्नानगृहे स्थापय। प्रेमलः हण्डीं स्नानगृहे निधाय पृच्छति, अधुना? प्रेमली निरदिशत्, सम्प्रति स्नानं कुरु। प्रेमलः स्नात्वा अपृच्छत्, अधुना किं करणीयम्? अधुना शब्दार्थान् पश्यामः। अवतार्य इत्यत्र अव उपसर्गः, तृ धातुः, लेप् प्रत्ययः च वर्तते। अधः आनीय इत्यर्थः। पृच्छति इत्यत्र प्रच् इति धातुः, लट् लकारः, प्रथमपुरुषः, एकवचनम् अस्ति। प्रश्नं करोति इत्यर्थः। अधुना इति अव्ययपदम् अस्ति। अस्मिन् समये अथवा इदानीम् इत्यर्थः। वदति इत्यत्र वद् इति धातुः, लट् लकारः, प्रथमपुरुषः, एकवचनम् अस्ति। कथयति इत्यर्थः। स्नानगृहे इत्यत्र स्नानगृह इति अकारान्तनपुंसकलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति। स्नानकोष्ठे इत्यर्थः। स्थापय इत्यत्र स्था इति धातुः, णिच् प्रत्ययः, लोट् लकारः, मध्यमपुरुषः, एकवचनं च वर्तते। स्थापनं कुरु। निधाय इत्यत्र नि उपसर्गः, धा इति धातुः, लेप् प्रत्ययः वर्तते। एतत् अव्ययम् अस्ति। संस्थाप्य इत्यर्थः। निरदिशत् इत्यत्र निर् उपसर्गः, दिश् धातुः, लङ् लकारः, प्रथमपुरुषः, एकवचनम् अस्ति। निर्देशं दत्तवती इत्यर्थः। सम्प्रति इति अव्ययपदम् अस्ति। अधुना इत्यर्थः। स्नानम् इत्यत्र स्नान इति अकारान्तनपुंसकलिङ्गशब्दः, द्वितीया विभक्तिः, एकवचनम् अस्ति। स्नान इति हिन्द्यर्थः। कुरु इत्यत्र कृ इति धातुः, लोट् लकारः, मध्यमपुरुषः, एकवचनम् अस्ति। आचर इत्यर्थः। करो इति हिन्द्यर्थः।
स्नात्वा इत्यत्र स्नाधातुः क्त्वा प्रत्ययः च वर्तते, अर्थात् स्नानं कृत्वा। अपृच्छत् इत्यत्र प्रच् इति धातुः लङ् लकारः प्रथमपुरुषः एकवचनं वर्तते। पृष्टवान् इत्यर्थः। करणीयम् इत्यत्र करणीय इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च वर्तते। कर्तव्यम् इत्यर्थः। इदानीम् अस्य भावार्थम् अवगच्छामः। पृच्छति अर्थात् प्रश्नं करोति। कः पृच्छति? प्रेमलः पृच्छति। प्रेमलः किं पृच्छति? अधुना किं करोमि इति प्रेमलः पृच्छति। प्रेमली किं वदति? अधुना हण्डीं स्नानगृहे स्थापय इति प्रेमली वदति। स्थापय अर्थात् स्थापनं कुरु। का स्थापनीया? हण्डी स्थापनीया। हण्डी कुत्र स्थापनीया? हण्डी स्नानगृहे स्थापनीया। प्रेमलः पुनः किं करोति? प्रेमलः पुनः पृच्छति। प्रेमलः किं कृत्वा पृच्छति? प्रेमलः निधाय पृच्छति। प्रेमलः किं निधाय पृच्छति? प्रेमलः हण्डीं निधाय पृच्छति। प्रेमलः हण्डीं कुत्र निधाय पृच्छति? प्रेमलः हण्डीं स्नानगृहे निधाय पृच्छति। प्रेमलः हण्डीं स्नानगृहे निधाय किं पृच्छति? प्रेमलः हण्डीं स्नानगृहे निधाय पृच्छति। अधुना किं करोमि इति। प्रेमली निरदिशत्। सम्प्रति स्नानं कुरु। प्रेमलः स्नात्वा अपृच्छत्। अधुना किं करणीयम्? निरदिशत् अर्थात् निर्देशम् अकरोत्। का निरदिशत्? प्रेमली निरदिशत्। प्रेमली किं निरदिशत्? सम्प्रति स्नानं कुरु इति प्रेमली निरदिशत्। अपृच्छत् अर्थात् पृष्टवान्। कः अपृच्छत्? प्रेमलः अपृच्छत्। प्रेमलः किं कृत्वा अपृच्छत्? प्रेमलः स्नात्वा अपृच्छत्। प्रेमलः स्नात्वा किम् अपृच्छत्? अधुना किं करणीयम् इति प्रेमलः स्नात्वा अपृच्छत्। तदा प्रेमली किम् अवदत् इति अग्रे पश्यन्तु। प्रेमली अवदत्, इदानीं हण्डीं यथास्थानं निधेहि। प्रेमलः हण्डीं संस्थाप्य शरीरं हस्तेन संस्पृश्य अकथयत्, अरे कीदृशं पुष्पमिव शरीरं लघुजातम्। अधुना शब्दार्थान् पश्यामः। यथास्थानम् इति अव्ययपदम् अस्ति, अर्थात् निश्चिते स्थाने। निधेहि इत्यत्र नि उपसर्गः, धा धातुः, लोट् लकारः, मध्यमपुरुषः, एकवचनम् अस्ति। स्थापय इत्यर्थः। संस्थाप्य इत्यत्र सम् उपसर्गः, स्था धातुः, णिच् तथा ल्यप् प्रत्ययौ स्तः। स्थापनं कृत्वा इत्यर्थः। शरीरम् इत्यत्र शरीर इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। देहम् इत्यर्थः। हस्तेन इत्यत्र हस्त इति अकारान्त पुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। करेण अथवा हस्तद्वारा इत्यर्थः। संस्पृश्य इत्यत्र सम् उपसर्गः, स्पृश् धातुः, ल्यप् प्रत्ययः अस्ति।
एतत् अव्ययपदम् अस्ति। स्पर्शं कृत्वा इत्यर्थः। अकथयत् इत्यत्र कथ् इति धातुः लङ् लकारः प्रथमपुरुषः एकवचनं वर्तते। उक्तवान् इत्यर्थः। कीदृशम् इत्यत्र कीदृश इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। कथम् इत्यर्थः। पुष्पम् इत्यत्र पुष्प इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। कुसुमम् इत्यर्थः। इव इति अव्ययपदं वर्तते। सदृशम् इत्यर्थः। शरीरम् इत्यत्र शरीर इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। देहम् इत्यर्थः। लघु इत्यत्र लघु इति उकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् भाररहितम् अथवा सूक्ष्मम्। जातम् इत्यत्र जात इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अभवत् इत्यर्थः। प्रेमली अवदत्। इदानीं हण्डीं यथास्थानं निधेहि। अवदत् अर्थात् उक्तवान् अथवा उक्तवती। का उक्तवती? प्रेमली उक्तवती। किम् उक्तवती? इदानीं हण्डीं यथास्थानं निधेहि इति प्रेमली उक्तवती। निधेहि अर्थात् स्थापय। का स्थापनीया? हण्डी स्थापनीया। हण्डी कुत्र स्थापनीया? हण्डी यथास्थानं स्थापनीया। इदानीं हण्डीं यथास्थानं निधेहि इति का अवदत्? इदानीं हण्डीं यथास्थानं निधेहि इति प्रेमली अवदत्। प्रेमलः हण्डीं संस्थाप्य शरीरं हस्तेन संस्पृश्य अकथयत्। अरे कीदृशं पुष्पमिव शरीरं लघु जातम्। अकथयत् अर्थात् उक्तवान् अथवा उक्तवती। कः अकथयत्? प्रेमलः अकथयत्। प्रेमलः किं कृत्वा अकथयत्? प्रेमलः संस्पृश्य अकथयत्। प्रेमलः किं संस्पृश्य अकथयत्? प्रेमलः शरीरं संस्पृश्य अकथयत्। प्रेमलः केन शरीरं संस्पृश्य अकथयत्? प्रेमलः हस्तेन शरीरं संस्पृश्य अकथयत्। प्रेमलः किं कृत्वा हस्तेन शरीरं संस्पृश्य अकथयत्? प्रेमलः संस्थाप्य हस्तेन शरीरं संस्पृश्य अकथयत्। प्रेमलः कां संस्थाप्य हस्तेन शरीरं संस्पृश्य अकथयत्? प्रेमलः हण्डीं संस्थाप्य हस्तेन शरीरं संस्पृश्य अकथयत्। प्रेमलः हण्डीं संस्थाप्य हस्तेन शरीरं संस्पृश्य किम् अकथयत्? प्रेमलः हण्डीं संस्थाप्य शरीरं हस्तेन संस्पृश्य उक्तवान् यत् अरे कीदृशं पुष्पमिव शरीरं लघु जातम् इति। किं जातं? शरीरं जातं। शरीरं कीदृशं जातं? शरीरं पुष्पमिव जातं। शरीरं पुष्पमिव कथं जातं? शरीरं पुष्पमिव लघु जातं। कस्य शरीरं पुष्पमिव लघु जातं? प्रेमलस्य शरीरं पुष्पमिव लघु जातं। प्रेमलः अग्रे किम् उक्तवान् इति अधुना पश्यामः। यदि त्वं प्रतिदिनम् एवमेव जलम् उष्णं कृत्वा मह्यं ददासि
तर्हि कियत् शोभनं भवेत्। प्रेमली अवदत्, किमहं न इति कथयामि, परन्तु अत्र कस्य आलस्यम्? इदानीम् अस्य भावं जानीमः। यदि इति अव्ययपदम् अस्ति, यदि इत्यर्थः, अगर इति हिन्द्यर्थः। त्वम् इत्यत्र युष्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् प्रेमली। प्रतिदिनम् इति अव्ययपदम्, अर्थात् प्रत्येकं दिनम्। एवमेव, एवम् एव इति पदविभागः, एतत् अव्ययपदम् अस्ति, अनेन प्रकारेण इत्यर्थः। जलम् इत्यत्र जल इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, नीरम् इत्यर्थः। उष्णम् इत्यत्र उष्ण इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, तप्तम् इत्यर्थः। कृत्वा इत्यत्र कृ धातुः क्त्वा प्रत्ययः। विधाय इत्यर्थः, कर्के इति हिन्द्यर्थः। मह्यम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः चतुर्थी विभक्तिः एकवचनम् अस्ति, अर्थात् मम कृते। ददासि इत्यत्र दा धातुः लट् लकारः मध्यमपुरुषः एकवचनम् अस्ति, यच्छसि इत्यर्थः। तर्हि इति अव्ययम् अस्ति, तो इति हिन्द्यर्थः वर्तते। कियत् इत्यत्र कियत् इति तकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, कितना इति हिन्द्यर्थः। शोभनम् इत्यत्र शोभन इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, उत्तमम् इत्यर्थः। भवेत् इत्यत्र भू इति धातुः विधिलिङ्ग् लकारः प्रथमपुरुषः एकवचनम् अस्ति, स्यात् इत्यर्थः। अहम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् प्रेमली। न इति निषेधार्थकम् अव्ययपदम् नहि इत्यर्थः। इति एतत् अव्ययपदम् अस्ति, एवम् अथवा इत्थम् इत्यर्थः। कथयामि इत्यत्र कथ् इति धातुः लट् लकारः उत्तमपुरुषः एकवचनम् अस्ति, वदामि इत्यर्थः। परन्तु इति अव्ययपदम् अस्ति, किन्तु इत्यर्थः। आलस्यम् इत्यत्र आलस्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अलसता अथवा मन्दता इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावं जानीमः। भवेत् अर्थात् स्यात्। किं भवेत्? शोभनं भवेत्। कदा शोभनं भवेत्? जलं प्राप्यते तर्हि शोभनं भवेत्। कीदृशं जलं प्राप्यते तर्हि शोभनं भवेत्? उष्णं जलं प्राप्यते तर्हि शोभनं भवेत्। वाक्ये ददासि इति क्रियापदस्य कर्तृपदं किं वर्तते? वाक्ये ददासि इति क्रियापदस्य कर्तृपदं त्वम् इति अस्ति। वाक्ये त्वम् इति पदं कस्यै प्रयुक्तम्? वाक्ये त्वम् इति पदं प्रेमल्यै प्रयुक्तम्। प्रेमली किं ददाति? प्रेमली जलं ददाति। प्रेमली जलं किं कृत्वा ददाति? प्रेमली जलम् उष्णं कृत्वा ददाति।
प्रेमली कदा जलम् उष्णं कृत्वा ददाति? प्रेमली प्रतिदिनं जलम् उष्णं कृत्वा ददाति। प्रेमली प्रतिदिनं कथं जलम् उष्णं कृत्वा ददाति? प्रेमली प्रतिदिनम् एवमेव जलम् उष्णं कृत्वा ददाति। प्रेमली कस्मै प्रतिदिनम् एवमेव जलम् उष्णं कृत्वा ददाति? प्रेमली मह्यं प्रतिदिनम् एवमेव जलम् उष्णं कृत्वा ददाति। वाक्ये मह्यम् इति पदं कस्मै प्रयुक्तम्? वाक्ये मह्यम् इति पदं प्रेमलाय प्रयुक्तम्। यदि प्रेमली प्रतिदिनं जलम् उष्णं कृत्वा प्रेमलाय ददाति तर्हि किं भवेत्? यदि प्रेमली प्रतिदिनं जलम् उष्णं कृत्वा प्रेमलाय ददाति तर्हि कियत् शोभनं भवेत्? प्रेमली किम् अवदत्? किमहं न इति कथयामि, परन्तु अत्र कस्य आलस्यम् इति प्रेमली अवदत्। अधुना अग्रिमं वाक्यं पश्यन्तु। प्रेमलः अवदत्, आलस्यं तु ममैव, परम् अग्रे आलस्यं न करिष्यामि। प्रेमली अवदत्, अस्तु, सम्प्रति आवां भोजनं कुर्वः। इदानीं शब्दार्थान् पश्यामः। अवदत् इत्यत्र वद् इति धातुः लङ् लकारः प्रथमपुरुषः एकवचनम् अस्ति। उक्तवान् इत्यर्थः। आलस्यम् इत्यत्र आलस्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अलसता अथवा मन्दता इत्यर्थः। तु इति अव्ययपदम्, तो इति हिन्द्यर्थः। मम इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। मे इत्यर्थः, अर्थात् प्रेमलस्य। एव इति निश्चयार्थबोधकम् अव्ययपदम्। हि इत्यर्थः। परम् इति अव्ययपदम्, परन्तु इत्यर्थः। अग्रे इत्यत्र अग्र इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। इतः परम् इत्यर्थः। न इति निषेधार्थबोधकम् अव्ययपदम्। न हि इत्यर्थः। करिष्यामि इत्यत्र कृ इति धातुः लृट् लकारः उत्तमपुरुषः एकवचनम् अस्ति। विधास्यामि इत्यर्थः। अस्तु इत्यत्र अस् इति धातुः लोट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। भवतु इत्यर्थः। ठीक है इति हिन्द्यर्थः। सम्प्रति इति अव्ययपदम् अस्ति। अधुना अथवा इदानीम् इत्यर्थः। आवाम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः द्विवचनम् अस्ति। अर्थात् प्रेमलः प्रेमली च। कुर्वः इत्यत्र कृ इति धातुः लट् लकारः उत्तमपुरुषः द्विवचनम् अस्ति। कर्तेः इति हिन्द्यर्थः। अधुना भावार्थम् अवगच्छामः। अवदत् अर्थात् उक्तवान्। कः उक्तवान्? प्रेमलः उक्तवान्। प्रेमलः किम् उक्तवान्? आलस्यं तु मम एव इति प्रेमलः उक्तवान्। न करिष्यामि। कः न करिष्यति? प्रेमलः न करिष्यति। प्रेमलः किं न करिष्यति? प्रेमलः आलस्यं न करिष्यति। प्रेमलः कदा आलस्यं न करिष्यति? प्रेमलः
अग्रे आलस्यं न करिष्यति। प्रेमली किम् अवदत्? अस्तु सम्प्रति आवां भोजनं कुर्वः इति अवदत्। अस्मिन् पाठे भवद्भिः दृष्टं यत् वाक्चातुर्येण किमपि कार्यम् आनन्देन कर्तुं शक्यते। यथा प्रेमली प्रेमलाय जलम् उष्णं कृत्वा दत्तवती, तथैव मित्राणि एतावता अस्माभिः 6ठः पाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।